लक्ष्मीशे योग निद्रां प्रभजति भुजगादीश तल्पे सदर्पा उत्पन्नौ दानवौ तच्छ्रवणमलमया गौमधुं कैटभं च दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुता आशुतौ नाशयन्ति दुर्गां देवीं प्रपद्ये शरणमहम् अशेष आपत्मूलनाय युद्धे निर्जित्य दैत्यस्त्रिभुवनमखिलं यस्तदीयेषु धिष्णे आस्थाप्य स्वान् विधेयान् स्वयमगमदसौ शक्रतां विक्रमेण तं सामात्याप्तमित्रं महिषमभिनिहत् आस्य मूर्धाधिरूढा दुर्गां देवीं प्रपद्ये शरणमहम् अशेष आपत् उन्मूलनाय विश्वोत्पत्ति प्रणाश स्थिति विकृति परे देवी घोरा मरारी त्रासात्रातुं कुलं न पुनरपि च महासङ्कटेष्वित्रिशेषु आविर्भूया पुरस्तादिति चरणनमते सर्वगीर्वाणवर्गां दुर्गां देवीं प्रपद्ये शरणमहम् अशेष आपत् उन्मूलनाय हन्तुं शुम्भं निशुम्भं विबुधगणनुतां हेमडोलां हिमाद्रौ आरूढां व्यूढदर्पान् युधि निहतवतीं धूम्रधचण्डमुण्डान् चामुण्डाख्यां दधानाम् उपशमित महारक्तबीजोपसर्गां दुर्गां देवीं प्रपद्ये शरणमहम् अशेष आपत् उन्मूलनाय ब्रह्मेश स्कन्दनारायण इति नरसिंहेन्द्रशक्तिस्वभृत्या कृत्वा हत्वा निशुम्भं जितविबुधगणं त्रासिताशेषलोकम् एकी भूयाथ शुम्भं रणशिरसि निहत्या स्थिताम् आथ खड्गां दुर्गां देवीं प्रपद्ये शरणमहम् अशेष आपत् उन्मूलनाय उत्पन्नानन्दजेति स्वयमवनितले शुम्भमन्यं निशुम्भं भ्रामर्याख्यारुणाख्या पुनरपि जननी दुर्गमाख्यं निहन्तुम्
शाकम्भरीति त्रुटितरिपुभटां रक्तदन्तेति जातां दुर्गां देवीं प्रपद्ये शरणमहम् अशेष आपत् उन्मूलनाय। त्रैगुण्यानां गुणानां अनुसरणकला केलिनानावतारैः त्रैलोक्यत्राणशीलां धनुजकुलवन वन्नीलीलां सलीलां देवीं सच्चिन्मयीं तां वितरित विनमत सत्रिवर्गापवर्गां दुर्गां देवीं प्रपद्ये शरणमहम् अशेष आपत् उन्मूलनाय। सिंहारूढां त्रिनेत्रीं करतल विलसत् शङ्खचक्रासि रम्यां भक्ताभीष्टप्रदात्रीं रिपुमथनकरीं सर्वलोकैकवन्द्याम् सर्वालङ्कारयुक्तां शशियुतमकुटां श्यामलाङ्गीं कृशाङ्गीं दुर्गां देवीं प्रपद्ये शरणमहम् अशेष आपत् उन्मूलनाय। त्रायस्वस्वामिनीति त्रिभुवन जननी प्रार्थना त्वयि पार्था पाल्यन्तेऽभ्यर्थनायां भगवति शिशव किन्वनन्या जनन्या। तत्तुभ्यं स्यान्नमस्येत् अवनत विबुधा क्लादिवीक्षा विसर्गा दुर्गां देवीं प्रपद्ये शरणमहम् अशेष आपत् उन्मूलनाय।